अथ एकविंशः सर्गः। ततो निपतितां तारां च्युतां तारामिवाम्बरात् शनैरास्वासयामास हनुमान् हरियूथपः। गुणदोषकृतं जन्तुः स्वकर्मफलहेतुकम् अव्यग्रस्तदवाप्नोति सर्वं प्रेत्य शुभाशुभम्। शोच्या शोचसिकं शोच्यं दीनं दीनानुकम्पसे कस्य कस्यानुशोच्योऽस्ति देहेऽस्मिन् बुद्बुदोपमे। अङ्गदस्तु कुमारोऽयं द्रष्टव्यो जीवपुत्रया आयत्यां च विधेयानि समर्थान्यस्य चिन्तय। जानास्य नियतामेवं भूतानामागतिं गतिं तस्माच्छुभं हि कर्तव्यं पण्डितेनेह लौकिकम्। यस्मिन् हरिसहस्राणि शतानि नियुतानि च वर्तयन्ति कृताशानि सोऽयं दिष्टान्तमागतः। यदयं न्यायदृष्टार्थः सामदानक्षमापरः गतो धर्मजितां भूमिं नैनं शोचितुमर्हसि। सर्वे च हरिशार्दूलाः पुत्रश्चायं तवाङ्गदः हरिरिक्षपतिराज्यं च त्वत्सनाथमनिन्दिते। ताविमौ शोकसन्तप्तौ शनैः प्रेरय भामिनी त्वया परिगृहीतोय मङ्गदः शास्तु मयि मेदिनीम्। सन्ततिश्च यथा दृष्टा कृत्यं यच्चापि साम्प्रतं राज्ञस्तत्क्रियतां सर्वमेष कालस्य निश्चयः। संस्कार्यो हरिराजस्तु अङ्गदश्चाभिषिच्यतां सिंहासनगतं पुत्रं पश्यन्ती शान्तिमेष्यसि। सा तस्य वचनं श्रुत्वा भर्तृव्यसनपीडिता अब्रवीदुत्तरं तारा हनूमन्तमवस्थितम्। अङ्गदप्रतिरूपाणां पुत्राणामेकतः शतं हतस्याप्यस्य वीरस्य गात्रसंश्लेषणं वरम्। न चाहं हरिराज्यस्य प्रभवाम्यङ्गदस्य वा पितृव्यस्तस्य सुग्रीवः सर्वकार्येष्वनन्तरः। नैहेषा बुद्धिरास्थेया हनूमन्नङ्गदं प्रति पिता हि बन्धुः पुत्रस्य न माता हरिसत्तम। न हि मम हरिराजसंश्रयात् क्षमतरमस्ति परत्र चेह वा अभिमुखहत वीरसेवितं शयनमिदं मम सेवितुं क्षमम्। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये किष्किन्धाकाण्डे एकविंशः सर्गः।